ॐ श्रीकृष्णपरब्रह्मणे नमः ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता चतुर्थोऽध्यायः चतुर्थोऽध्यायः ज्ञानकर्म सन्न्यासयोगः श्रीभगवानुवाच श्रीभगवानुवाच जन्म कर्म च मे दिव्यम् जन्मकर्म च मे दिव्यम् ये यो वेत्ति तत्त्वतः यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्मा त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुना नैति मामेति सोऽजुना जन्म कर्म च मे दिव्यमेव यो तत्त्वतः जन्म कर्म च मे दिव्यमेव यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोर्जुन त्यक्त्वा देहं पुनर्जन्म नैति मामेति च मे यो तत् तः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽजुना जन्म कर्म च मे दिव्यमेव वेति दत्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽजुना वीतरागभयक्रोधा वीतरागभय क्रोधा मन्मया मामुपाश्रिताः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा बहवो ज्ञान तपसा पूता मद्भावमागताः पूतामद्भावमागता वीतरागभयक् क्रोधा मन्मया मामुपाश्रिताः वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः बहवो ज्ञानतपसा पूता ीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः मीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता ये यथा मां प्रपद्यन्ते ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् तां तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मम वर्तमानुवर् न्ते मनुष्याः पार्थ सर्वशः मनुष्याः पार्थ सर्वशः ये यथा माम् प्रपद्यन्ते तांस्तथैव भजाम्यहम् ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्याः पार्थसर्वशः ये यथा मां प्रपद्यन्ते तां तथैव मम वर्त्मानुवर्तन्ते मनुष्याः काङ्क्षन्तः कर्मणां सिद्धिम् काङ्क्षन्तः कर्मणां सिद्धिम् यजन्त इह देवताः यजन्त इह देवताः क्षिप्रं हि मानुषे लोके क्षिप्रं हि मानुषे लोके सिद्ध सिद्धिर्भवति कर्मजा सिद्धिर्भवति कर्मजा काङ्क्षन्तः कर्मणां सिद्धि यजन्त इह देवताः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रम् हि मानुषे लोके सिद्धिर्भवति कर्मजा क्षिप्रं हिमानुषे लोके सिद्धिर्भवति कर्मजा काङ्क्षन्तः कर्मणां सिद्धि यजन्त इह देवताः क्षिप्रं हिमानुषे लोके सिद्धिर्भवति कर्मजा काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रम् हिमानुषे लोके सिद्धिर्भवति कर्म चातुर्वर्ण्यम् मया सृष्टम् चातुर्वर्ण्यम् मया सृष्टम् गुणकर्म विभागशः गुणकर्म विभागशः तस्य कर्तारमपि माम् तस्य कर्तारमपि मा विद्य कर्तारकर्तारमव्य चातुर्वर्ण्यम् मया सृष्टुणकर्म विभागशः चातुर्वर्ण्यम् मया सृष्टङ्गुणकर्म विभागशः तस्य कर्तारमपि मां तस्य कर्तारमपि मां विद्धर्तारमव्ययम् चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्धकर्तारमव्ययम् चातुर्वर्ण्यम् मया सृष्टम् गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य हरिः ॐ तत्सत् हरिः ॐ तत्सत्